नमस्ते। आवयोः संस्कृतपठनम् अत्र 2017 मध्ये नार्थ कैरोलिना राज्ये आरम्भम् अभवत्। यत्र यत्र संस्कृतगङ्गा प्रावहत् तत्र तत्र एतत् गीतं गीतवन्तौ इति अस्य मुद्रणस्य विशेषः। ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृतभवनम्, रचयेम संस्कृतभवनम्। इष्टिकां विना मृत्तिकां विना केवल सम्भाषणा विधया, संस्कृत सम्भाषणा कलया। ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृतभवनम्, रचयेम संस्कृतभवनम्। शिशुबालानां स्मितमृदुवचने, युवयुवतीनां मञ्जुभाषणे, वृद्धगुरूणां वत्सलहृदये रचयेम संस्कृतभवनम्, रचयेम संस्कृतभवनम्। अरुणोदयतः सुप्रभातं शुभरात्रिं निशि संवदेम, दिवानिशिं संस्कृतवचनेन रचयेम संस्कृतभवनम्, रचयेम संस्कृतभवनम्। सोदर सोदरी भावबन्धुरं मातृप्रेमतो बहुजनरुचिरं, वचनललितं श्रवणमधुरं रचयेम संस्कृतभवनम्, रचयेम संस्कृतभवनम्। मूलशिला सम्भाषणमस्य हिन्दुजनैक्यं शिखरमुन्नतं, सोपानं श्रवणादिविधानं रचयेम संस्कृतभवनम्, रचयेम संस्कृतभवनम्। ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृतभवनम्, रचयेम संस्कृतभवनम्, रचयेम संस्कृतभवनम्, रचयेम संस्कृतभवनम्।